इयम आकाशवाणी। संप्रति वार्ताः श्रूयन्ताम्। प्रवाचिका साधना शर्मा। प्रथमं मुख्यः वार्ताः। प्रधानमंत्री श्री नरेन्द्र मोदी अद्य मिस्र देशस्य राष्ट्रपतिना अब्दुल फतह अल सिसी इत्यमुना सह अमिलत्। प्रधानमंत्री नरेन्द्र मोदी समुदीरितवान् यत् आपातकालः देशस्य इतिहासे अन्धकाराध्यायः वर्तते। केन्द्रम् असम प्रदेशे जलौघ प्रभावितेभ्यः पूर्णं सहयोगं प्रददाति। ऋतु विभागस्य अनुसारेण आगामिषु चतुर्ष् दिवसेष् देशस्य मध्यपूर्वीय भागेष् उत्तर पश्चिमीय भागेष् च दिल्ल्यां मुम्बय्याम् अपि च तेषाम् उपनगरेष् वृष्टिः सम्भाव्यते। अपि च रूसस्य निज सैन्य समवायस्य वैग्नरस्य प्रमुखः प्रशासनेन सह संघर्षं न्यूनीकर्तुं पारस्परिक वार्तां सहमतिं प्रकटित कृतवान्। प्रधानमंत्री श्री नरेन्द्र मोदी अद्य मिस्र देशस्य राष्ट्रपतिना अब्दुल फतह अल सिसी इत्यमुना सह अमिलत्। एतस्मिन् अवसरे उभयोः देशयोः मध्ये रणनीतिक सहयोगस्य दृढीकरण विषये चर्चा समभवत्। उभाभ्यां नेतृभ्यां व्यापार निवेश ऊर्जा समेत्य जनानां मध्ये सौमनस्य स्थापनार्थम् अपि चर्चा विहिता। राष्ट्रपतिना अब्दुल फतह अल सिसी इत्यमुना श्रीमोदीवर्यः ऑर्डर ऑफ द नाइल इत्यनेन सम्मानेन सभाजितः। अयं मिस्रदेशस्य सर्वोच्च राजकीय सम्मान पुरस्कारः अस्ति। नेतृभिः द्विपक्षीय सम्बन्धान् रणनीतिक सहभागितां यावत् समेधितुं सन्धि प्रपत्रे हस्ताङ्कनानि कृतानि। इतः पूर्वं प्रधानमन्त्रिणा हेलियोपोलिस कॉनवेल्थ वॉर ग्रेव कब्रिस्तानस्य अपि यात्रा कृता। तत्र तेन त्रिशताधिक चतुस्सहस्र हुतात्म वीर भारतीय सैनिकेभ्यः श्रद्धांजलिः समर्पितः। अमेरिका मिस्र देशयोः स्वीय यात्रायाः साफल्येन परिसमाप्त्यनन्तरं श्रीमोदी अद्य रात्रौ विमानेन दिल्लीं प्रत्यागमिष्यति। तेन अल हकीम मस्जिद इत्यस्यापि अवलोकनं कृतम्, यत्र पुरावशेष मन्त्री डॉ मुस्तफा नजीरी इत्येषः तस्य स्वागतम् अकरोत्। प्रधानमन्त्री बोहरा समुदायस्य नेतृभिः साकम् अपि अमिलत्। एकस्मिन् ट्वीट सन्देशे प्रधानमन्त्रिणा कथितं यत् मस्जिद मिस्र देशस्य समृद्ध धरोहरस्य संस्कृतेश्च यथार्थं प्रमाणम् अस्ति। प्रधानमन्त्री श्री नरेन्द्र मोदी आपातकालस्य विरोधे संस्थितेभ्यः वीरेभ्यः अपि च देशस्य लोकतान्त्रिक भावनां सुदृढीकर्तुं कृतप्रयासेभ्यश्च श्रद्धांजलिं समर्पितवान्। तेन ट्वीट सन्देशं माध्यमेन समुदीरितं यत् आपातकालः देशस्य इतिहासे अन्धकारस्य अध्यायः वर्तते। श्रीमोदी अकथयत् यत् आपातकालः भारतीय संविधाने निहितानां मूल्यानां विपरीतमस्ति, अपि च एतत् न कदापि विस्मर्तुं शक्यते। गृहमन्त्री अमितशाहः वर्षाधिक्येन जलाप्लावम् उद्दिश्य चिन्तां प्रकटितवान्। सममेव पीडितेभ्यः पूर्णं सहयोगः प्रदास्यते इत्यपि उक्तवान्। श्रीशाहः ट्वीट सन्देश माध्यमेन प्रोक्तवान् यत् तैः मुख्यमन्त्री हेमन्त बिस्वा शर्मा इत्येषः केन्द्रसर्वकारपक्षतः पूर्ण सहयोगाय आश्वासितः। तेन इदमपि प्रोक्तं यत् राज्ये राष्ट्रिय आपद विमोचन बलस्य कार्यकर्तारः आपद उद्धरण कार्येष् संलग्नाः सन्ति। गृहमन्त्रिणा प्रोक्तं यत् एतां स्थितिं सम्मुखीकर्तुं पूर्ण प्रयासाः जायमानाः सन्ति। दिल्ल्याम् अद्य प्रातः कालस्य प्रारम्भः वृष्ट्या अभवत्। राजधान्यां वर्षा श्वः पर्यन्तम् अतिवृष्टिः सम्भाव्यते।
ऋतु विभागस्य अनुसारेण आगामिषु चतुर्षु दिवसेषु देशस्य मध्यपूर्वीय भागेषु उत्तर पश्चिमीय भागेषु च वृष्टिः सम्भाव्यते। ऋतु विभागेन वायव्य प्रवाडः मुम्बई यावत् सम्प्रापणस्य घोषणा कृता। संस्कृत वार्तायाः संस्करणम् इदम् इदानीम् आकाशवाणीतः प्रसार्यते। समम् एव अयम् कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsoneir.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। रूसस्य निजसैन्य समवायस्य वैगनर इत्यस्य प्रमुखः येवगेनी प्रिगोज्जिनः प्रशासनेन सह संघर्षं न्यूनीकर्तुं पारस्परिक वार्तान्तर्गतं स्वसैनिकान् निकटवर्तिनं देशं बेलारूसं गन्तुं आदेशं प्रायच्छत्। रूसस्य राष्ट्रपति कार्यालयस्य क्रेमलिनस्य प्रवक्ता दिमित्री पेस्कोवः घोषणां कृतवान् यत् वैगनर सैनिकानां बेलारूस गमने सति येवगेनी पिकोछिनोपरि सशस्त्र विद्रोहस्य विवादं न प्रवर्तिष्यते। केन्द्रीय वित्त मन्त्री निर्मला सीतारमणः अद्य उक्तवती यत् प्रधानमन्त्रिणः नरेन्द्र मोदिनः अमेरिकीय यात्रा ऐतिहासिकी अस्ति। एषा यात्रा उभयोः देशयोः मध्ये लक्ष्याणां विभिन्नेषु क्षेत्रेषु रणनीतिगत सहभागितायै परिभाषां प्रयच्छति। ग्रीक देशे संसदीय आसनेभ्यः अद्य द्वितीयं वारं मतदान प्रक्रिया जायमाना अस्ति। अस्मिन् मतदाने पूर्व प्रधानमन्त्री किरियाकोस इत्येषः बहुमतैः विजयं प्राप्स्यति इति अनुमीयते। बांग्लादेशारक्षिणा संघटनस्य बांग्लादेश जमात उल अंसार फिल हिंदान शरकिया शमीन महफूज इति नामना नव आतंकी संघटनस्य संस्थापकः शमीन महफूज उर्फ मैनारिंग मोरोगः गतरात्रौ राजधानीतः ढाकातः निगृहीतः। तस्य समीपात् विस्फोटकाः निगृहीताः। शमीन महफूजः त्रयैः अन्यैः समूहैः सह मिलित्वा ऊनविंशत्यधिक द्विसहस्र ईस्वीयात् एतत् संघटनं निर्मितवान्। उत्तराखण्ड राज्ये इन्फ्रास्ट्रक्चर वर्किंग समूहस्य तृतीयं G20 उपवेशनं श्वस्तनात् आरभ्य अस्य मासस्य 28 दिनांकं यावत् नरेन्द्रनगरे प्रचलिष्यति। एतदर्थं सज्जा कार्याणि जायमानानि सन्ति। टिहरी जनपद प्रशासनेन प्रस्तावित सभास्थले अपि च पार्श्वस्थ क्षेत्रेषु सुरक्षायाः दृढोपायाः प्रकल्पिताः सन्ति। अत्रान्तरे उपवेशनेऽस्मिन् भागग्रहणार्थं वैदेशिक प्रतिनिधयः देहरादूनस्य जेली ग्राण्ड विमानपतने आगम्यमानाः सन्ति। अवसरेऽस्मिन् पुष्पगुम्फैः राज्यस्य पारम्परिक वाद्ययन्त्रैः अपि च स्थानीय लोकनृत्य प्रदर्शन पुरस्सरं तेषां भव्यं स्वागतं विधीयते। बर्लिन नगरे विशेष ओलम्पिक स्पर्धायां अन्तिम दिने भारतीय दलस्य पार्श्वे 57+100 पदकानि सन्ति। यः भारतस्य पदकानां संख्या आहत्य 96 आसीत्। इदानीम् अन्ते पुनरेकवारं मुख्याः वार्ताः। प्रधानमन्त्री श्रीनरेन्द्रमोदी अद्य मिस्रदेशस्य राष्ट्रपतिना अब्देल फतह अल सिसी इत्यमुना सह अमिलत्। प्रधानमन्त्री नरेन्द्रमोदी समुदीरितवान् यत् आपातकाल देशस्य इतिहासे अन्धकाराध्याय वर्तते। केन्द्रम् असमप्रदेशे जलौघ प्रभावितेभ्य पूर्णं सहयोगं प्रददाति। इति वार्ताः।